इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। आयव्यय संकल्पनासत्रस्य प्रथमः भागः समाप्तः। संसदः उभयसदने सप्ताहत्रयानन्तरम् अग्रिममासस्य 9 दिनाङ्के द्वितीयचरणाय पुनः उपस्थास्यतः। प्रधानमन्त्री नरेन्द्रमोदी नवदेहल्यां प्रधानमन्त्रिकार्यालयेन सह अन्यद्वयोः सार्वकारिकभवनयोः उद्घाटनं सेवातीर्थत्वेन अकरोत्। संसदीयनिर्वाचने प्रचण्डविजयानन्तरं बांग्लादेशो नेशनलिस्ट पार्टीति दलम् अग्रिमसर्वकारस्य निर्माणाय सज्जमस्ति। प्रधानमन्त्री मोदी च निर्णायकविजयाय बीएनपीति दलप्रमुखं तारिक रहमानम् अभिनन्दयन् उक्तवान् यत् भारतं लोकतान्त्रिकस्य बांग्लादेशस्य समर्थनाय प्रतिबद्धमस्तीति। विश्व रेडियो दिवसस्य स्मरणार्थम् आकाशवाणी रायपुरम् एकं सम्मेलनम् आयोजयति, यत्र उदयोन्मुखप्रौद्योगिकीनां मध्ये माध्यमस्य विकसिता भूमिका अन्वेषिता भवति। अपि च चेन्नईनगरस्य एमए चिदम्बरम क्रीडाङ्गणे नीदरलैण्डदेशेन सह यूएसए देशः संघर्षाय कटिबद्धोऽस्ति। अथ वार्ताः विस्तरेण। आयव्ययकसत्रस्य प्रथमः भागः अद्य समाप्तः। संसदः उभयसदने सप्ताहत्रयानन्तरम् अग्रिममासस्य 9 दिनाङ्के द्वितीयचरणाय पुनः समागमिष्यतः। सत्रस्य प्रथमः भागः गतमासस्य 28 दिनाङ्के राष्ट्रपतिवर्यायाः अभिभाषणेन आरब्धः आसीत्। द्वितीयश्च भागः एप्रिल मासस्य 2 दिनाङ्कपर्यन्तं प्रवर्तते। लोकसभायाम् अद्य सत्रस्य प्रथमचरणस्य अन्तिमे दिने यदा मध्याह्ने 12 स्थगनानन्तरं सभा सम्मिलिता, तदा बहवः मन्त्रिणः स्वमन्त्रालयसम्बद्धपत्राणि पट्टिकायां स्थापितवन्तः। ततः परं पीठासीन अधिकारिपदासीना सन्ध्या रे वर्या अग्रिममासे पुनः सभां कर्तुं सभां स्थगितवती। तत्पूर्वं पीठासीन अधिकारिणा प्रश्नोत्तरकालः स्वीकृतः, यस्मिन् केन्द्रीयस्वास्थ्यमन्त्री जेपी नड्डा कोडीन आधारित कफ सिरप इत्यस्य सेवनेन सम्बद्ध मृत्योः विषये प्रश्नानाम् उत्तरम् अददात्। श्री नड्डा अवदत् यत् देशे कोडीन आधारितस्य कफ सिरप इत्यस्य सेवनेन न कस्यापि मृत्युः अभवदिति। परन्तु विपक्षस्य कोलाहलात् श्री नड्डा स्वप्रतिक्रियां समापयितुम् असमर्थः अभवत्। कांग्रेस पक्षस्य, टीएमसी पक्षस्य, डीएमके दलस्य च सदस्याः मध्यसभाम् आगत्य कोलाहलं कर्तुम् आरब्धवन्तः। यदा विरोधः अन्ववर्तत तदा सभा मध्याह्ने 12 स्थगिता। राज्यसभायाम् अद्य आयव्ययकसत्रस्य प्रथमचरणस्य अन्तिमदिने शून्यप्रहरस्य प्रश्नोत्तरकालस्य च कार्याचरणं सुगमतया सम्पन्नम् अभवत्। उच्चसभायां प्रश्नोत्तरकाले अनुपूरकाणां प्रश्नानाम् उत्तरं दत्त्वा कृषकाणां कल्याणमन्त्री शिवराज सिंह चौहानः अवदत् यत् प्रधानमन्त्रिणः नरेन्द्रमोदीवर्यस्य नेतृत्वे देशे सर्वत्र कृषकाणां प्रत्येकं समस्यां समापयितुं निरन्तरं प्रयत्नाः क्रियमाणाः सन्तीति। सः अवदत् यत् कृषकाणाम् उत्पादनानां सुरक्षितसञ्चयार्थं सर्वकारेण कृषिमूल्य संरचनाकोषः निर्मितः अस्तीति। पश्चात् उच्चसदनम् अग्रिममासे पुनः मिलितुं विरामाय स्थगितम्। प्रधानमन्त्री नरेन्द्रमोदी अद्य दिल्लीनगरे सेवातीर्थसङ्कुलस्य उद्घाटनम् अकरोत्, यत्र तस्य नूतनः कार्यालयः भविष्यति। सेवातीर्थं च स्थानान्तरणानन्तरं प्रथमैव निर्णये प्रधानमन्त्रिणा नरेन्द्रमोदिना पीएम राहत इति योजना लक्षपति दीदी द्विगुणीकृत्य कृषि अवसंरचना निधिरपि द्विगुणितोऽस्ति। स्टार्टअप इंडिया इत्यस्मै 10,000 कोटिरूप्यकाणां निधिश्च अनुमोदितः। श्रीमोदी कृषकाणां, महिलानां, यूनां, दुर्बलनागरिकाणां च कृते महत्वपूर्णेषु निर्णयेषु हस्ताक्षरं कृतवान्। प्रधानमन्त्री नरेन्द्रमोदी अद्य बांग्लादेश राष्ट्रवादी दलस्य अध्यक्षेण तारिक रहमानेन सह वार्तालापं कृत्वा बांग्लादेशनिर्वाचने उल्लेखनीयाय विजयाय अभिनन्दनं कृतवान्। सामाजिकान्तर्जालीय सन्देशे श्रीमोदी अवदत् यत् बांग्लादेशस्य जनानाम् आकाङ्क्षाः पूरयितुं भारतदेशः श्रीरहमानस्य प्रयत्नाय समर्थनं च प्रेषितवान् इति। ऐतिहासिक सांस्कृतिक सम्बन्धयोः निकटप्रतिवेशिरूपेण उभयोः राष्ट्रयोः जनानां शान्त्यै, प्रगत्यै, समृद्ध्यै च भारतस्य प्रतिबद्धता पुनः दृढीक्रियते इति मोदीवर्यः अवदत्।
अवधेयं यत् अध्यक्षस्य तारिक रहमानेत्यस्य नेतृत्वे बीएनपी इति बांग्लादेश नेशनलिस्ट पार्टीति दलेन त्रयोदशे सामान्यनिर्वाचने बहुमतम् अधिक्रम्य देशे अग्रिमं प्रशासनं निर्मातुं सज्जताधिकारः प्राप्तोऽस्ति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। संसदीय कार्यमन्त्री किरेन रिजिजुः अवदत् यत् लोकसभायां विपक्षनेतारं राहुल गान्धिं विरुध्य भाजप सदस्येन निशिकान्त दुबे इत्यनेन प्रस्तुतस्य मूलप्रस्तावस्य विषये अग्रिमनिर्णयः अध्यक्षेण सह परामर्शानन्तरं भविष्यतीति प्रसारमाध्यमेन सह वार्तालापं कुर्वन् श्री रिजिजुः अवदत् यत् प्रस्तावः विशेषाधिकारसमित्यै नीतिसमित्यै वा विचारणीयः भविष्यतीति। राष्ट्रपतिः द्रौपदी मुर्मुः अद्य अवदत् यत् विकसितराष्ट्रस्य निर्माणे न केवलं राजनैतिकस्थिरतायाः सुदृढतायाः अर्थव्यवस्थायाः च आवश्यकता भवति, सहैव हि स्वस्थानां शिक्षितानां च उत्तरदायिनां नागरिकाणामपि आवश्यकता भवतीति। राष्ट्रपतिः नवदेहल्यां सशक्तभारताय कर्मयोगस्य विषये राष्ट्रव्याप्याभियानं सम्बोधयन्ती आसीत्। सा नागरिकान् निष्कपटतया परिणामान् त्यक्त्वा समर्पणेन च कार्ये ध्यानं दातुम् उद्बुद्धवती। किसी भी देश के संतुलित और समग्र विकास के लिए भौतिक प्रगति में नैतिकता और आध्यात्मिकता के समायोजन अत्यंत आवश्यक है। आर्थिक प्रगति से समृद्धि बढ़ती है तथा तकनीकी प्रगति नवाचार, दक्षता और प्रतिस्पर्धा को बढ़ावा देती है। ये एक समृद्ध राष्ट्र की नींव रखते हैं, लेकिन नैतिकता विहीन आर्थिक और तकनीकी विकास समाज में असंतुलन पैदा कर सकते हैं। वस्त्रोद्योग मंत्री गिरिराज सिंहः भारत अमेरिका देशयोर्मध्ये वाणिज्य व्यवहारेति विषये जनेषु भ्रमोत्पादनाय विपक्षीय दलानां निन्दाम् अकरोत्। संसद भवनात् बहिः वार्ताकारैः सह वार्तालापं कुर्वन् श्री सिंहवर्यः अवदत् यत् केन्द्रीय कृषिमन्त्री शिवराज सिंह चौहानः वाणिज्यमन्त्री पीयूष गोयलश्च स्पष्टम् अकुरुतां यत् कृषकाणां हितं न बाधयिष्यते इति। आकाशवाणी वार्ताहरेण सह विशेषरूपेण वार्तालापं कुर्वन् नेशनल कमोडिटी एंड डेरिवेटिव्स एक्सचेंज लिमिटेड इत्यस्य प्रबन्धनिदेशकः अरुण रास्ते इत्येषः अवदत् यत् लघुकृषकाणां हितस्य रक्षणार्थं गोधूमः, तण्डुलः, दुग्धं, कुक्कुटपालनम् इत्यादीनि कृषिवस्तूनि अनुबन्धात् बहिष्कृतानि सन्तीति। आकाशवाण्याः रायपुरस्थेन केन्द्रेण छत्तीसगढ़-राज्ये अद्य विश्व रेडियो दिवसस्य उपलक्ष्ये सम्मेलनम् आयोजितम्, यत्र उदयोन्मुखप्रौद्योगिकीनां मध्ये आकाशवाण्याः माध्यमरूपेण विकसिता भूमिका अन्वेषिता। यूनेस्को संस्थायाः सहयोगेन रायपुरनगरे अयं विशिष्टः कार्यक्रमः आयोजितः आसीत्। छत्तीसगढ़स्य मुख्यमन्त्री विष्णुदेव साई मुख्यातिथिरूपेण अस्मिन् कार्यक्रमे भागम् अगृह्णात्। अस्मिन् कार्यक्रमे आकाशवाण्याः महानिदेशकः राजीव जैनः, यूनेस्को संस्थायाः सम्प्रेषण सूचना क्षेत्रोपदेशकः हज्जाज माले इत्येषः, नैके प्रतिनिधयः, पद्मश्री पुरस्कारेण पुरस्कृताः जनाः, विविधक्षेत्राणां विशेषज्ञाः च भागं भजितवन्तः। उपराष्ट्रपतिः सीपी राधाकृष्णन्वर्यः, प्रधानमन्त्री नरेन्द्र मोदी च अस्मिन् अवसरे शुभाशयाः प्रेषितवन्तौ। थाईलैण्ड देशस्य बैंकॉक नगरे अद्य आरब्धायां 26,200 महिला एशिया कप राइजिंग स्टार्स इत्येतस्यां हॉकी स्पर्धायां भारते इति दलेन गतविजेतृरूपेण स्वस्य अभियानं समारब्धम्। आईसीसी पुरुष T20 इति क्रिकेट विश्वचषक क्रीडायां जिम्बाब्वे देशः अद्य अपराह्ने कोलंबो नगरे समूह बी क्रीडायां ऑस्ट्रेलिया देशं 23 धावनाङ्कैः पराजयत। अत्रान्तरे दिल्लीनगरे केनडा संयुक्त अरब अमीरात देशयोर्मध्ये समूह डी क्रीडायाः आयोजनं प्रचलति। चेन्नईनगरस्य MA चिदम्बरम क्रीडाङ्गणे अमेरिका देशः नीदरलैण्ड देशं सम्मुखीकरिष्यति। क्रीडा च निश्चितकालानन्तरं सायं 7 आरप्स्यते। प्रथमकन्दुकश्च 7:30 प्रक्षेपयिष्यते इति निश्चितमस्ति। इति वार्ताः।